श्रीमद्भगवद्गीता अथ प्रथमोऽध्यायः अर्जुनविषादयोगः धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः मामकाः पाण्डवाश्चैव किमकुर्वत सञ्जया सञ्जयौवाच दृष्ट्वा तु पाण्डवानीकम् व्यूढम् दुर्योधनस्तदा राजा राजावचनमब्रवीत् पश्यैताम् पाण्डुपुत्राणाम् आचार्यमहतीं च मूं व्यूढाम् द्रुपदपुत्रेण तव शिष्येण धीमता अत्र शूरामहेश्वासा भीमार्जुनसमायुधि युयुधानो विराटश्च द्रुपदश्च महारथः दृष्टकेतुश्चेकितानः काशीराजश्च वीर्यवान् पुरुजित्कुन्तीभोजश्च शैव्यश्च नरपुङ्गवः युधामन्युश्च विक्रान्त उत्तमौजाश्च वीर्यवान् सौभद्रोद्रौपदेयाश्च सर्व महारथाः अस्माकं तु विशिष्टाये तान्निबोध तान् निबोध नायका मम सैन्यस्य संज्ञार्थं तान् ब्रवीमि ते भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामाविकर्णश्च सौमदत्तिर्जयद्रथः अन्ये च बहवः शूरा मदर्थे त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः अपर्याप्तं तदस्माकम् बलम् भीष्माभिरक्षितम् भी पर्याप्तम् द्विजमेतेषाम् बलम् भीमाभिरक्षितम् भी अयनेषु च सर्वेषु यथाभागमवस्थिताः भीष्ममेवाभिरक्षन्तु भी भवन्तः सर्व एव हि तस्य सञ्जनयन् हर्षम् कुरुवृद्धः पितामहः सिंहनादं विनद्योच्चैः शङ्खं गद्मौ प्रतापवान् ततः शङ्खाश्च भेद्यश्च पणवानकगोमुखाः सहसैवाभ्यहन्यन्ता सशब्दस्तु मुलोभवत् ततः श्वेतैर्हयैर्युक्ते महति स्यन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रदध्मतुः पाञ्चजन्यम् हृषिकेशो देवदत्तम् धनञ्जयः पौण्ड्रं दध्मौ महाशङ्खम् भीमकर्मावृकोदरः अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सह देवश्च सुघोषमणिपुष्पकौ काश्यस् स्थापयित्वा रथोत्तमम् भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिताम् उवाच पार्थपश्यैतान् समवेतान् कुरुनिति तत्रापश्यत् स्थितान् पार्थः पितृन्नथ पितामहान् आचार्यान् मातुलान् भ्रातृन् पुत्रान् पौत्रान् सखींस्तथा श्वशुरान् सहृदश्चैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेयः सर्वान् बन्धून व्यस्थितान् कृपया परयाविष्टो विषीदन्निदमब्रवीत् अर्जुनौवाच दृष्ट्वे मम स्वजनं कृष्ण युयुत्सुं समुपस्थितम् सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपथुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं स्रंसते हस्तात् त्वश्चैव परिदह्यते न च शक्नोम्यवस्थातुम् भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोनुपश्यामि हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यम् सुखानि च किं नो राज्येन गोविन्द किम् भोगैर्जीवितेन वा येषामर्थे काङ्क्षितम् नो राज्यम् भोगास् सुखानि च तैमेववस्थिता युद्धे प्राणां धनानि च आचार्याः पितरः पुत्रा तथैव च मातुलाः श्वशुराः पौत्राः शालासम्बन्धिनस्तथा एता न हन्तुमिच्छामि नतोऽपि मधुसूदना अपि त्रैलोक्यराज्यस्य किं नो नु महीकृते निहत्य धार्तराष्ट्रा का प्रीति स्याज्जनार्दना पापमेवाश्रयेदस्मान् हत्वैतानाततायिनः तस्मानार्हवयम् हन्तुम् धार्तराष्ट्रान् स्वबान्धवान् स्वजहं हि कथं हत्वा सुखिनः स्याम माधव यद्यप्येतेन पश्यन्ति लोभोपहत चेतसः कुलक्षयकृतं दोषं मित्रद्रोहे च पातकम् कथं न ज्ञेयमस्माभिः पापादस्मान्निवर्तितुम् कुलक्षयकृतं दोषम् प्रपश्यद्विजनार्दना कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनाः धर्मे नष्टे कुलं कृत्स्नम् I <laughs>